परंतु अस्मिन् सत्रे कथं सः ताडयति प्रक्षेपणं करिष्यति सः तु मन्दं मन्दं गत्वा सः गच्छति परन्तु सः तीव्रेण तत्र कन्दुकस्य प्रक्षेपणं करुणादस्थलः दलस्य दलनायकः अभिषेक दुबे महोदयः सः तु सम्यक्तया उपरिभवति तदा एव पादाभ्यां वेगेन तत्र धावन तदीयः पर्यायः प्रचलन् अस्ति यत् तत्र षटकम् उत्तमरिट् अपकन्दुकं त्रिहिट् इति उत्तरे चितः ते उत्तमरीत्या सम्बन्ध अभिषेकाकृतः किन्तु साधुतया तस्य तेन कन्दुकेन अहं चलति